वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ह्यस्तनपाठे अस्माभिः वर्णानाम् उच्चारणविषये किञ्चित् आलोचना कृता। अद्यतनपाठे तस्य इतोपि किञ्चित् अग्रे अवशिष्टः विषयः स आलोच्यः वर्तते। अस्माभिः यद्दृष्टं मुखे प्रामुख्येन पञ्चस्थानानि उच्चारणस्य सन्ति। कण्ठः, तालु, मूर्धा, दन्ताः, ओष्ठौ चेति। एवञ्च तत्र वर्णोच्चारणविषये पञ्चस्थानानि तत्तत् स्थाने जिह्वामूल जिह्वामूलं जिह्वाग्रं जिह्वामध्यम् अथवा ओष्ठौ इति एतेषां परस्परं यः स्पर्शः भवति अथवा किञ्चित् विवरं तत्र तिष्ठति अथवा विवरात् वायुः निस्सरति, अ, कियान् वायुः तत्र व्यवह्रियते इति वैचित्र्यं वर्णोच्चारणात् पूर्वं तत्तत् स्थाने का स्थितिः जायते, वर्णोच्चारणानन्तरं वा का स्थितिः जायते इति विषये अस्माभिः आलोचना कृता। तत्र अधुना यथा कण्ठः इति स्थानमस्ति, तत्र के वर्णाः उच्चारयितुं शक्यन्ते इति विषये किञ्चित् द्रष्टव्यम्। परन्तु इतोपि सम्यक् स्थानं भवति दन्ताः इति। दन्तस्थाने यदि आलोचनं कुर्मः तर्हि तद् अन्यत्र नेतुं शक्यते। तर्हि दन्ते दन्तमूले जिह्वायाः पूर्णरूपेण स्पर्शः कृतश्चेत् त, थ, त, थ, न इति पञ्चवर्णाः उच्चार्यन्ते इति अतिस्पष्टं वर्तते। तत्रापि अ, यदि जिह्वायाः जिह्वाग्रभागस्य दन्तमूलात् किञ्चित् दूरस्थापनं क्रियते, विवरं क्रियते, एवञ्च वायुः ततः निस्सार्यते, तदा स्स् इति एवं ध्वनिः भवति। तत्र यदि कण्ठध्वनिरपि योज्यते तर्हि अ, स इति एवं रूपेण शब्दः श्रूयते। स तत्र घर्षणम् इति किञ्चित् अस्ति। तर्हि यथा दन्तमूले दन्तमूलजिह्वाग्रभागयोः परस्परं दूरत्वं कृत्वा वायोः निस्सरणेन यथा अत्र एकः वर्णः उच्चार्यते तद्वत् पञ्चसु स्थानेषु भवति न वा इति विचार्यम्। यथा त, थ, द, ध, न इति सम्पूर्णस्पर्शेण अत्र पञ्चवर्णाः उच्चारितः, तद्वत् कण्ठेऽपि क, ख, ग, घ, ङ, मूर्ध्नि ट, ठ, ड, ढ, ण, तालुनि च, छ, ज, झ, ञ, एवञ्च ओष्ठयोः स्थाने प, फ, ब, भ, म इति एवं रूपेण सर्वेषु स्थानेषु पञ्चवर्णाः सम्पूर्णस्पर्शेण उच्चार्यन्ते इति तत्र स्पष्टम् अवगम्यते। परन्तु यथा सवर्णः वर्तते, अ, यथा तत्र प्रयासः वर्तते, वर्णोच्चारणात् पूर्वं या स्थितिः अस्ति सा, एवञ्च वर्णोच्चारणकाले यत् क्रियते तत् वर्णोच्चारणानन्तरं या स्थितिः भवति इति सम्पूर्णा प्रक्रिया यदि तत्र तत्र अन्येषु स्थानेषु आरोप्यते तर्हि तथा वर्णानाम् उच्चारणं सम्भवति न वा इति प्रयासः कर्तव्यः। तर्हि स इति एवम् उच्चारणं जातम्। जिह्वायाः अग्रभागस्य किञ्चित् पृष्ठे यत् दन्तमूलादपि किञ्चित् पृष्ठं गत्वा यत्र तालु इति उच्यते तत्र गत्वा यदि वयं तथा विवरं कृत्वा वायुनिस्सारणं कृत्वा वर्णमुच्चारयामः तर्हि श श इति एवं रूपेण ध्वनिर्भवति।
ततः परं मूर्ध्नि यदि तथा स्थानं कुर्मः, जिह्वाग्रभागस्य पृष्ठे नयनं कृत्वा तत्र किञ्चित् वक्रता कर्तव्या, किञ्चित् विवरं कर्तव्यं। तद्विवरात् वायुः निस्सारणीयः। तर्हि य इति एवं रूपेण षकारः, अयं मूर्धन्यः षकारः इति उच्यते। एवं त्रयः वर्णाः तु अत्यन्तं स्पष्टं दृश्यन्ते। के ते इति चेत् स, श, श इति एवं त्रयः सन्ति। यथा अत्र त्रयः वर्णाः एवं वायुघर्षणेन उत्पन्नाः, तद्वत् कण्ठे प्रयासः कर्तव्यः। तथा सम्भवति वा? यदि कण्ठे प्रयासः क्रियते, किं कर्तव्यमस्ति? किञ्चित् आकुञ्चनं कर्तव्यं, सम्पूर्णं पिधानं वायुनलिकायाः न कर्तव्यम्। एवञ्च घर्षणध्वनिः तत्र कर्तव्यः। किं भवेत्? ह इति एवं हकारस्य उच्चारणं भवेत्। यतोहि स इति उच्चारणे आदौ विवरं वायुघर्षणं, ततः परं बृहदाकारः क्रियते मुखविवरस्य। तद्वदत्र यदि किञ्चित् कण्ठाकुञ्चनं कृतं, ततः परं वायुनिस्सारणं कृतं, कण्ठस्य विस्तारः कृतः, तर्हि नलिकायाः उद्घाटनं कृतं, तर्हि ह हकारस्य उच्चारणं भवति। तर्हि वयम् इदं वक्तुं शक्नुमः, स, श, ष एतत् सदृशः, एतत् सदृशप्रयत्नेन कण्ठे उच्चार्यमाणः वर्णः कः इति चेत् ह इति आगतम्। तथा प्रयासः पञ्चस्थानानि सन्ति, चतुर्षु स्थानेषु एवं रूपेण दृश्यते। यद्यपि ह विषये तथा घर्षणं स्पष्टं नास्ति, किञ्चित् भेदः वर्तते, तस्यापि गणना भवेत् अग्रे। तद्वत् ओष्ठस्थाने यदि एवं घर्षणरूपध्वनिं कृत्वा, यथा उफ्, अत्र वर्णोच्चारणं न सम्भवति, ध्वनिरेव न आयाति। एवं किमपि भवेत्, तत्र तथा वर्णः वर्णः निर्मातुं न शक्यः इति क्लेशः वर्तते। एवञ्च यथा स, श, ष, ह इति समानप्रयत्नेन उच्चारिताः वर्णाः सन्ति, तस्मात् एतेषां नाम एते उष्णाः, ऊष्माणः इति उच्यन्ते। ऊष्मन् शब्दः वर्तते, ऊष्मन्, तस्य रूपम् ऊष्मा, ऊष्माणौ, ऊष्माणः इति रूपं भवति। तर्हि तत्र एते ऊष्माणः इति चतुर्णां नाम ऊष्माणः। तत्रापि यथा त्रिषु स, श, ष इति त्रिषु घर्षणध्वनिः अत्यन्तं स्पष्टः, तथा हकारे नास्ति। तस्मात् हकारस्य गणना अग्रे यदा करिष्यते, तदा तस्य अन्यत्रापि गणना कर्तव्या भवति, सभेदोऽपि गणनीयो भवति इति सूक्ष्मता तत्र वर्तते। अधुना यथा अस्माभिः मुखविवरस्य तत्र तत्र पञ्चसु स्थानेषु सम्पूर्णं स्पर्शं कृत्वा पञ्चवर्णाः उच्चारिताः, ततः परं किञ्चित् विवरं कृत्वा वायुनिस्सारणं कृत्वा ध्वनिं कृत्वा चत्वारः वर्णाः, प्रतिस्थानम् एकैकः, ओष्ठयोः न तथा वर्णः न दृष्टः, तस्मात् चत्वारः वर्णाः कृताः। अधुना तदेव मुखविवरं विवरं यद्वर्तते, तथैव कर्तव्यं। ततः किञ्चित् अल्पं वा उद्घाटनं कर्तव्यं स्यात्। यथा य इति वर्णः उच्चार्यते, य य वर्ण उच्चारणकाले काले किं दृश्यते इति चेत् ओष्ठ ओष्ठ जिह्वा पार्श्वयोः मुखस्य उपरि भागे स्पर्शः भवति, परन्तु मध्ये विवरम् अस्ति। एवञ्च ततः वायुनिस्सरणं यथा सकारस्य समये कृतम् अथवा शकारस्य समये कृतं, तद्वत् अत्र न क्रियते, तस्मात् घर्षणध्वनिर्नास्ति। तथापि अल्पविवरं तथैव संस्थाप्य घर्षणध्वनिम् अकृत्वा वर्णः उच्चार्यते चेत् एवं य इति वर्णः उच्चार्यते इति स्पष्टम्। यथा य इति वर्णः उच्चारितः, अयं च य वर्णः
तालुनि तालु यत् स्थानं वर्तते तत्र उच्चारितः। अस्माकं पञ्चस्थानानि सन्ति, तर्हि य सदृशः वर्णः पञ्चसु स्थानेषु सम्भवति वा इति द्रष्टव्यमस्ति। तर्हि यथा य, तर्हि दन्तस्थाने ल वर्णः वर्तते, परन्तु य य वर्णस्य उच्चारणकाले यथा स्पष्टं विवरं भवति, कदापि सम्पूर्णस्पर्शः न भवति, तद्वत् ल उच्चारणकाले सम्पूर्णः स्पर्शः भवति, तथा विवरणं विवरं सर्वदा न तिष्ठति इति किञ्चित् भेदः वर्तते इति अवलोक्यम्। तद्वत् अग्रे ऋ वर्णः वर्तते, तत्र तद्विवरम् अपेक्षितमस्ति, परन्तु ऋ वर्णसमये यथा परम्परया अस्माभिः उच्चारणं श्रुतं तथा यदि साधु तर्हि जिह्वायाः अग्रभागस्य किञ्चित् कम्पः भवति। यथा र उच्चारणकाले जिह्वा कम्पः भवति, तद् विवरम् अस्ति, एवञ्च तत् किञ्चित् पिहितं भवति, किञ्चित् उद्घाटितं भवति, जिह्वायाः एवं कम्पनं भवति र। तद्वत् मूर्धस्थानि मूर्धनि ऋ इति एवं रूपेण तस्य उच्चारणं भवति। एतत् यथा यकारस्य उच्चारणं येन प्रयत्नेन अथवा यथा स्थितिं कृत्वा क्रियते, तथा स्थितिं कृत्वा पञ्चसु स्थानेषु वर्णाः सम्भवन्ति न वा इति अस्माकम् अयं विषयः वर्तते। तर्हि यथा ऋ वर्णः वर्तते, तत् स्थाने एकः वर्णः उच्चारणीयः, यथा य र र वर्णः अस्ति, ऋ वर्णः अपरः वर्तते, र वर्णः उच्चारणीयः। र वर्णसमये कम्पः भवति, सम्पूर्णः स्पर्शः न भवति, परन्तु ल उच्चारणसमये तु सम्पूर्णः स्पर्शः दृश्यते। तथापि तस्य गणना अत्र एतेषु कृता वर्तते। एते अन्तस्थाः इति उच्यन्ते, य र ल व। अधुना वकारस्य उच्चारणं कथम् इति चेत् द्वयोः ओष्ठयोः विवरं कृत्वा एव वर्णः उच्चार्यः, सम्पूर्णं मेलनं न कर्तव्यं। यथा प इति उच्चारणसमये ओष्ठयोः परस्परं स्पर्शः भवति, परन्तु अधुना किञ्चित् विवरं तथैव स्थापनीयम्, तदा वर्णोच्चारणं कठिनं भवेत्। तदा विद्वद्भिः किं कृतम्, उपरितना दन्तपङ्क्तिः, अधस्तनः ओष्ठः इति द्वयोः सम्बन्धः कृतः। इयं दन्तपङ्क्तिः वर्तते, अयम् ओष्ठः वर्तते, द्वयोः सम्बन्धः कृतः। एवञ्च यथा यदि तत्र चित्रं मदीयं चित्रं द्रष्टुं शक्यं, तर्हि एवं रूपेण अधस्तन ओष्ठः उपरितन दन्तपङ्क्त्या सह संयुक्तः भवति। एवञ्च तदा वर्णस्य उच्चारणं कर्तव्यं, तदा व व इति उच्चारणं भवति। जनाः किं कुर्वन्ति, ओष्ठयोः मेलनं कुर्वन्ति, ब इति उच्चारयन्ति, परन्तु अयं यथा प फ ब भ इति स्थाने यः बकारः भवति, तस्मात् अस्य न कोऽपि भेदः भवति, तत्रापि ओष्ठयोः स्पर्शः भवति, ब इति भवति। अयं यः अन्तस्थः उच्यते, सोऽपि यदि ब भवेत्, तर्हि वर्गीयः बकारः एवञ्च अन्तस्थः बकारः, द्वयोः न कोऽपि भेदः तदा स्यात्, तस्मात् अत्र समस्या भवति। उच्चारणविषये यः नियमः वर्तते, सः तु वकारस्य दन्तोष्ठम् उच्चारणस्थानम् इति उक्तं, दन्तोष्ठम् इति। तर्हि दन्तोष्ठम् इति विषये विविधाः विकल्पाः भवन्ति, यत् दन्ताश्च ओष्ठाश्च इति अनयोः समाहारः, तर्हि दन्तोष्ठम् इति समाहारः भवति चेत्, तर्हि के दन्ताः के वा ओष्ठाः इति अत्र यदि प्रश्नः, तर्हि एवम् अत्र विनोदेन उच्यते, सर्वेपि दन्तः सर्वेपि ओष्ठाः समम् आनीयाः, तर्हि तत् कथं भवेत्, एवम् उच्चारणं न कर्तुं शक्यं, तदा कठिनं भवेत्। तर्हि एकः एव ओष्ठः दन्तपङ्क्तिद्वयं, तदा किम् उच्चारणं सम्भवेत्, तत्करणमेव कठिनं भवति। तर्हि एवं रूपेण चतुर्णाम् एकवारम् आनयनं, यथा हि दन्त ओष्ठ इत्युक्तं, तर्हि सर्वादौ सर्वेषां ग्रहणमेव नियमतः आपतति, तेन न सम्भवति चेत् त्रयाणां क्रियतां। त्रिषु अपि द्वौ ओष्ठौ एका दन्तपङ्क्तिः, अथवा द्वौ ओष्ठौ उपरितना दन्तपङ्क्तिः, द्वौ ओष्ठौ अधस्तना दन्तपङ्क्तिः, अथवा दन्तपङ्क्तिद्वयम् उपरितन ओष्ठः, दन्तपङ्क्तिद्वयम् अधस्तन ओष्ठः इति एवं रूपेण, अथवा
एका एव दन्तपङ्क्तिः, एकः एव ओष्ठः, तर्हि केवलम् उपरितनः एव उपरितना दन्तपङ्क्तिः, उपरितनः ओष्ठः गृहीतः चेत् तदापि न सम्भवति। अधस्तनपङ्क्तिः, अधस्तन ओष्ठः गृहीतः चेदपि न सम्भवति। तर्हि किं कर्तव्यम्? उपरितना दन्तपङ्क्तिः, अधस्तनः ओष्ठः एवं क्रियते, तदा व इति उच्चारणं संभवति। वकारस्य दन्तोष्ठम् इति उच्चारणम् उक्तमस्ति। याः संभावनाः सन्ति, याः स्थितयः सम्भवन्ति, ताभिः वर्णोच्चारणं न भवति, तस्मात् वकारस्य दन्तोष्ठम् इति उच्चारणम् उक्तमस्ति, तत् सम्यक् भवतु। तर्हि वकारस्य उच्चारणकाले इदम् अवधेयं, व इति उच्चारणं क्रियते चेत् यथाशास्त्रम् उच्चारणं वर्तते। एवञ्च तत्र विवरं किञ्चित् अस्ति एव। व इति उच्चारणकाले किञ्चित् विवरं भवति, सम्पूर्णरूपेण स्पर्शस्तु नास्ति। एवं रूपेण य ल व र, य र ल व इति चत्वारः वर्णाः तत्र तत्र उच्चारिताः। यथा ओष्ठ ओष्ठं गृहीत्वा द्वयोः द्वयोः ओष्ठयोः साहाय्येन तु तथा वर्णः न सम्भवति, परन्तु दन्तः ओष्ठश्च इति एवं मेलनं कृत्वा वकारः उच्चारितः, लकारः दन्तस्थाने उच्चारितः, यकारः तालुस्थाने, मूर्धनि रेफः र वर्णः उच्चारितः, तथा कंठे कश्चित् वर्णः सम्भवति वा? अयमस्ति प्रश्नः। तो किं कर्तव्यं तर्हि? कंठे यथा प्रतिस्थानं समानप्रयत्नेन वर्णाः निर्मातव्यः, तर्हि पञ्चवर्णाः निर्मातव्याः। यथा अस्माभिः क, तत् अत्र क, तत्र त, क च ट त प इति एवं वर्णाः उच्चारिताः, तद्वत् अत्रापि उच्चार्याः। यथा ऊष्माणः उच्चारिताः, स श ष ह, परन्तु ओष्ठयोः तादृशवर्णः न जातः। तद्वदत्र यकारः यथा उच्चारितः तथा पञ्चवर्णाः भवेयुः, परन्तु कण्ठे तथा वर्णः न सम्भवति, तस्मात् अन्तस्थाः चत्वारः एव सन्ति। तत्रापि वकारः वस्तुतः द्वयोः स्थानयोः मिश्रणेन उच्चारितः वर्तते, शुद्धस्थानेन उच्चारितः नास्ति इति अत्र अवधेयम्। तर्हि एवं रूपेण अत्र तत्तत्स्थानात् के वर्णाः सम्भवन्ति, अवशिष्टाः सर्वप्रधानाः सन्ति स्वराः। स्वृ शब्दोपतापयोः इति कश्चित् धातुः वर्तते। स्मृ शब्दोपतापयोः इति धातुः स्वर्यन्ते, अर्थात स्वयं राजन्ते, स्वर्यन्ते शब्दन्ते इति स्वराः, अथवा स्वर्यन्ते उदात्तादिभिः स्वयं राजन्ते इति वा स्वराः। तत्र स्मृ इति शब्दकरणे उपतापः इति अर्थः अत्र न गृह्यते, शब्दकरणम् अथवा शब्दनम् इति अर्थः गृह्यते। तर्हि स्वर्यन्ते शब्दन्ते इति स्वराः, अथवा उदात्ताभिः स्वयं राजन्ते इति वा स्वराः इति एवं रूपेण स्वरशब्दस्य तत्र अर्थः उच्यते। तर्हि ये स्वराः इति उच्यन्ते तत्र किमस्ति? यथा कण्ठः अस्ति, कण्ठस्य सम्पूर्णम् उद्घाटनं कृत्वा ये वर्णाः सम्भवन्ति ते उच्चार्याः। तर्हि ओ आ इति स्थाने मुखस्यापि किञ्चित् उद्घाटनं भवति, तस्यापि गणना अग्रे कर्तव्या अस्ति। इदम् अवधेयम्। यथा सामान्यस्थितौ मुखस्य कुत्रापि अधिकम् उद्घाटनं न कृतं, कुत्रापि पिधानं न कृतं। सामान्यवायुः यथा मुखात् निस्सरेत् आगच्छेत् आगच्छेत् इति तथा स्थितिः यदि क्रियते, मुखे कुत्रापि कस्यापि अंशस्य, मुखे कस्यापि स्थानस्य कस्यापि भागस्य ईषदपि परिवर्तनम् अकृत्वा यदि कश्चित् वर्णः सम्भवति तर्हि सः अस्ति अ। एवं रूपेण यः वर्णः स एव अ। वङ्गभाषायाम् अ इति कुर्वन्ति। अत्र देहली समीपे अथवा हिंदी प्रदेशे, उत्तर प्रदेशे, हिमाचल प्रदेशे इति एतेषु राज्येषु अकारस्य मया इदमपि श्रुतमस्ति,
पाठदानकाले शिक्षकाः अपि एवं पाठयन्ति। अ इति यदा पाठदानं कर्तव्यं तत्र ते वदन्ति ए आ ई ई, तत्र ए एव पाठयन्ति। तर्हि ए इति उच्चारणकाले मुखस्य अपरं स्थानं तालुस्थानं तैः व्यवहृतमस्ति, सः अधिकः प्रयत्नः वर्तते। तस्मात् तत् शुद्धम् उच्चारणम् अवर्णस्य नास्ति। वङ्गप्रदेशे यथा अ इति स्थाने अ इति वदन्ति, तत्रापि मुखस्य एवं कम्बुवत् आकारः कर्तव्यः भवति। तस्मात् तदपि उच्चारणं संस्कृतक्षेत्रे दुष्टमस्ति। वङ्गभाषायाः कृते तत् साधु स्यात्, परन्तु संस्कृतस्य उच्चारणम् अ इति नैव भवेत्। तस्मात् अ आ आ इति उच्चारणस्य काले मुखस्य अधिकम् उद्घाटनं भवति इति अवधेयम्। तस्मात् तस्य विवृतः प्रयत्नः इति अग्रे गणना कृता वर्तते। भवतु यथा तत्र अ आ इति वर्णाः तत्र उच्चारिताः, तद्वत् अ, यत् तालुस्थानं तत्र इ ह्रस्वः दीर्घः इ ई इति वर्णद्वयं तत्र सम्भवति। तद्वत् यत् मूर्धस्थानं वर्तते मूर्धा, तत्र ऋ इति वर्णः उच्चारणीयः। दन्तस्थानं वर्तते तत्र ल वर्णः उच्चारणीयः। एवं रूपेण अत्र एते वर्णाः जाताः। ओष्ठस्थाने उ उ इति ह्रस्वः दीर्घः प्लुतश्च, तस्य भेदाः, एतेषां भेदाः अग्रे भविष्यन्ति। तस्मात् तदा तेषां सविस्तरम् आलोचनं करिष्यामः। अधुना तु उ। तर्हि पञ्चसु स्थानेषु के के स्वराः इति चेत् कण्ठे अ आ, तस्य प्लुतभेदः अ इति। दन्तस्थाने कः स्वरः इति चेत् ल इति स्वरः वर्तते। मूर्धस्थाने ऋ इति स्वरः, तालुस्थाने इ इति स्वरः, ओष्ठयोः उ इति स्वरः इति। एते शुद्धस्थानं व्यवहृत्य उच्चारिताः स्वराः सन्ति। शुद्धस्थानम् इत्युक्ते कण्ठः एव, तालु एव, मूर्धा एव इति शुद्धस्थानं। स्थानमिश्रणं कृतं नास्ति एतेषाम् उच्चारणकाले। अग्रे अग्रेपि स्वराः सन्ति, यथा ए ऐ इति द्वयमस्ति, परन्तु अत्र कण्ठः तालु च इति द्वयम् अत्र स्थानं गृह्यते, तदा अस्य उच्चारणं भवति। तस्मात् एकारस्य ऐकारस्य च उच्चारणे एवं मिश्रस्थानव्यवहारः वर्तते। परन्तु यत् मुखविवरस्य आदितः आन्तं यावत् यत् उद्घाटनमस्ति तत्तु अस्ति एव। तस्मात् ए ऐ इति एवं रूपेण एतत् स्वरद्वयं कण्ठसहितं तालु यदि गृह्यते तर्हि एवम् उच्चारणं भवति। तद्वत् ओ इति एकः स्वरः अस्ति, औ इति अपरः, ओ औ इति। तत्र कण्ठः ओष्ठौ च इति मिश्रस्थानम् एतेषाम् उच्चारणार्थम् आवश्यकं भवति। तस्मात् ओकार औकारयोः कण्ठोष्ठम् उच्चारणस्थानं वर्तते। एवं रूपेण अत्र ए ऐ इति अनयोः मिश्रस्थानं, ओ औ इति अनयोः अपि मिश्रस्थानम्। अत्रापि एकारस्य उच्चारणं प्रायः एते दीर्घाः एव सन्ति, तथापि जनाः ए इति किञ्चित् ए इति उच्चारणं कुर्वन्ति, परन्तु संस्कृते एवम् उच्चारणं नास्ति। ए इत्येव तस्य दीर्घत्वम् अस्ति। ऐ इति वर्णस्य उच्चारणकाले ए इत्येव जनाः वदन्ति। तत्रापि ऐ इति वर्णस्य उच्चारणं साधु उच्चारणं किम् इति चेत् अ इ इति वर्णद्वयं समीपं लेख्यम्, अ इ, एवञ्च द्रुतम् उच्चारणं कर्तव्यम्। ऐ ऐ ऐ ऐ इदम् उच्चारणम् ऐ इति वर्णस्य वर्तते। अ इ इति वर्णयोः समीपं लेखनं कृत्वा द्रुतम् उच्चारणं कर्तव्यम्। ईकारः दीर्घः कर्तव्यः, तदा ऐ इति यद् उच्चारणं तद् ऐकारस्य उच्चारणम् अस्ति इति अवधेयम्। ओकारस्य उच्चारणे सामान्यतः क्लेशः न भवति। केचित् यथा वङ्गप्रदेशे अ इत्यपि ध्वनिः वर्तते, अन्यासु भाषासु आङ्ग्लभाषायाम् अस्ति, मराठीभाषायामपि डॉक्टर इति वदा वदन्ति, तदा
अ इति ध्वनिः आवश्यकः भवति। आङ्ग्लभाषाप्रभावात् अस्माकं भारतीयभाषासु अपि अयं ध्वनिः अङ्गीकृतः। तस्मात् हिन्दीभाषिकाः अपि वदन्ति डॉक्टर, वङ्गप्रदेशे अपि वदन्ति डॉक्टर, मराठी सर्वत्र डॉक्टर इति। तर्हि अ इति ध्वनिः संस्कृते नास्ति, भारतीयभाषासु प्रायः अयं ध्वनिः नास्ति, परन्तु आङ्ग्लभाषाप्रभावात् अयम् अङ्गीकृतः वर्तते आ। परन्तु अस्माकं तु ओ इति ध्वनिः वर्तते ओ। तर्हि आ ओ इति अनयोः भेदः वर्तते। यथा करोति इति यद्रूपम् अस्ति तत्र केचित् जनाः करोति करोति इति एवम् उच्चारयन्ति, तद् दुष्टं। करोति ओकारः वर्तते। ओकारोच्चारणकाले प्रायः बहूनां तथा समस्या न भवति, परन्तु ह्रस्वः क्रियते, ओ इति कुर्वन्ति। ओ इति नास्ति, ओ इति दीर्घः वर्तते। एवञ्च औ विषये पुनः समस्या वर्तते। यथा ओकारस्य तद्वत् औकारस्य उच्चारणम् ओ इत्येव प्रायः बहुत्र कुर्वन्ति, परन्तु तत् सम्यक् नास्ति। तत्र किं कर्तव्यम्? अ उ इति वर्णयोः समीपं लेखनं कर्तव्यम्। अ दीर्घः उकारः औ, तस्य द्रुतम् उच्चारणं कर्तव्यम्। औ औ औ इति। ऐ औ इति अनयोः विषये उच्चारणविषये समस्या अस्ति। तत्र यथा एकं तन्त्रम् उक्तं यत् अ इ इत्यनयोः लेखनं कृत्वा ऐ इति उच्चार्यते चेत् तद् उच्चारणं भवेत्। तर्हि देवै देवै हि विसर्गः अस्ति अग्रे, परन्तु देवै इति एवं रूपेण उच्चारणं स्यात्। अथवा रामः रामौ रामौ। अत्र यथा हिंदी भाषायां मासगणना क्रियते, तत्र अप्रैल मासः वर्तते, ततः परं मई मई इति मासः वर्तते। मई इति अत्र ऐकारस्य उच्चारणं श्रूयते मई। यदि मकारः न स्यात् तर्हि ऐ इति उच्चारणं भवेत्, मई अथवा ऐ। मकारः नास्ति चेत् एवं रूपेण। तर्हि हिंदी भाषायां मई इति उच्चारणकाले यथा ऐ ध्वनिः श्रूयते स ध्वनिः अत्र आवश्यकः वर्तते। एवं रूपेण ऐ औ इति अनयोः उच्चारणे किञ्चित् सावधानता आवश्यकी अस्ति। एवं रूपेण एते स्वराः। इतोपि किञ्चित् अग्रे गन्तव्यमस्ति। उच्चारणविषये उक्तमस्ति नासिका अनुस्वारस्य उच्चारणं नासिका इति, केवलं नासिका। ओम उच्यताम्। तत्र व्यञ्जनेषु यः लकारः अस्ति तथा च तत्र स्वरे यः लवर्णः अस्ति वर्णः अस्ति तत्र हम्म। द्वयोः कः भेदः उच्चारणस्थाने? स्थानं तु द्वयोः समानमेव, प्रयत्ने भेदः भवति। उच्चारणस्थानं सर्वेषां समानं। यथा कण्ठ यत् अ क वर्गः हकारः अ, एवञ्च विसर्गः, तस्य आलोचना न कृता। एतेषाम् उच्चारणस्थानं तु तदेव। भेदः कुत्र वर्तते? स्थानानि पञ्च एतावन्तः स्वराः सन्ति अथवा वर्णाः सन्ति। यथा कंठे एव पंच स्पर्शं कृत्वा पंचवर्णाः उच्चारिताः, किञ्चित् विवरं कृत्वा वायुघर्षणं कृत्वा ह इति वर्णः कृतः, विवरं कृतं परन्तु वायुघर्षणं न कृतं, वर्णः एव न जातः। एवञ्च मुखं सम्पूर्णम् उद्घाटितं, अ इति वर्णः जातः। एवं रूपेण स्थानं तदेव। पार्थक्यं कुत्र वर्तते इति चेत् मुखस्य वर्णोच्चारणात् पूर्वं या स्थितिः भवति अथवा वर्णोच्चारणानन्तरं या स्थितिः भवति, तदनुसारं वर्णेषु अयं भेदः भवति इति अत्र बोद्धव्यं वर्तते। तस्मात् ल ल इति विषये उच्चारणविषये स्थानं तु समानमेव अस्ति, प्रयत्ने भेदः। अत्र यः अभिप्रेतः भेदः सः कः इति चेत् ल इति उच्चारणकाले किञ्चित् विवरं स्यात्, ल इति उच्चारणसमये पूर्णम् उद्घाटनं स्यात्, परन्तु तत् तथा तत्र न दृश्यते इति किञ्चित् समस्या दृश्यते। परन्तु यथा परम्परम् अस्माभिः यत् आलोचितं, यथा सर्वैरपि उच्चार्यते तदेव इदं लकारस्य उच्चारणं वर्तते, लकारस्य वा उच्चारणं वर्तते। तत्र इदानीं किम् अस्माभिः कर्तव्यं? परन्तु यथा य इति उच्चारणकाले विवरं स्पष्टम् अस्ति, तद्वत् स्पष्टं विवरं
अन्येषु अन्तस्थवर्णेषु अथवा अन्येषाम् अन्तस्थवर्णानाम् उच्चारणकाले न दृश्यते अथवा तथैव तेषां स्वभावः वर्तते इति मन्यताम्। किम् अधिकं वक्तव्यं। यथा ह इति उच्चारणसमये किं कृतं, अ, तत्र घर्षणध्वनिः तथा स्पष्टः नास्ति, परन्तु तथा प्रयत्न अथवा तत्र एतद् विहाय अन्यत् न सम्भवति इति उच्यताम्। यथा य इति उच्चारणसमये किञ्चित् विवरं यत् कृतं तत् सम्भवति, परन्तु ल उच्चारणकाले तथा विवरं कृत्वा कश्चित् वर्णः सम्भवति वा? विवरं नास्ति इति वयं वदामः, परन्तु विवरं कुर्मश्चेत् कश्चित् वर्णः तथा सम्भवति वा? यदि न सम्भवति, एवम् अस्ति तत्र स्थितिः। तस्मात् अनिवार्यतया इदम् उच्चारणम् इत्यपि अत्र किञ्चित् ग्राह्यम्। तर्हि एतावता किम् आयातम् इति चेत् अनुस्वारस्य उच्चारणविषये विषयम् अहम् आरब्धवान्। अनुस्वारस्य उच्चारणं नासिका इति उच्यते। तर्हि केवलं नासिका इत्येव उच्चारणस्थानं वर्तते। यथा अ इति उच्चारणसमये मुखस्य कस्यापि स्थानस्य कुत्रापि स्पर्शादिकं न कृतं, तर्हि तत्र एवं रूपेण कोऽपि विशिष्टः प्रयत्नः नासीत्, साधु सम्यक्। परन्तु अनुस्वारोच्चारणकाले किं कर्तव्यमिति चेत् मुखे तथा कस्यापि स्थानस्य कुत्रापि स्पर्शादिकं किमपि न कर्तव्यं। यथा जनाः चिन्तयन्ति अनुस्वारस्य उच्चारणं कर्तव्यं चेत् परन्तु इति उच्चारणे काचित् समस्या वर्तते। सम्पूर्णमुखस्य पिधानं कृतं भोः, तदा इति पिधानं न कर्तव्यं। तर्हि अ इति वर्णोच्चारणकाले यथा मुखस्य विवरं सम्पूर्णम् उद्घाटितम् आसीत् तत् तथैव भवतु, नैसर्गिकस्थितिः इति वयं वदामः। तर्हि नैसर्गिकस्थितौ मुखं स्थापनीयं। कथमिति चेत् इति। अधुना नासिकायाः अपि आनयनं कर्तव्यम्, परन्तु नासिकायाः आनयनार्थं वायुः नासिकातः प्रेरणीयः वर्तते। वायुः नासिकातः प्रेरणीयः चेत् कण्ठात् बहिरानयनम् अथवा मुखात् बहिरानयनं क्वचित् तस्य रोधः कर्तव्यः स्यात्, तद्विना न सम्भवति। तर्हि कुत्र रोधः कर्तव्यः? कण्ठे रोधः। यत् प्रथमं रोधस्य स्थानं किमस्ति, तत् प्रथमं तु कण्ठः एव वर्तते। तर्हि कण्ठे रोधः कर्तव्यः। यदि ततः रोधं कृत्वा नासिकाद्वारा वायुः आनेतुं शक्यः, तर्हि तत् इति किञ्चित् एवं कण्ठे रोधः कर्तव्यः भवति, तदा इदम् उच्चारणं सम्भवति। इति नासिकायाः व्यवहारः। तर्हि नासिकानुस्वारस्य इति उच्चारणं चेत् एवं रूपेण भवेत्, परन्तु अनुस्वारस्य पृथक् उच्चारणं कदापि न भवति, एकाकी उच्चारणं न भवति। कश्चित् स्वरः भवति, स्वरानन्तरम् अयं ध्वनिः भवति। यथा आ, तर्हि आङ्, अङ्, अथवा यदि स्वरः व्यञ्जनञ्च क अ अनुस्वारः, तर्हि कम्। अत्र इदमपि अवधेयमस्ति यत् स्वरस्य उच्चारणानन्तरम् अनुस्वारस्य ध्वनिर्भवति। का अथवा आ इति अनन्तरमस्ति। आ इति शुद्धः स्वरः, ततः परम् अनुस्वारः। यतोहि अनुस्वारः पृथक् वर्णत्वेन गणितः वर्तते। तस्मात् आङ् इति द्वयोः पृथक् उच्चारणम् आवश्यकमस्ति। अत्र इदम् अपि अवलोक्यं यत् यथा स्वराः सन्ति तेषां शुद्धम् उच्चारणम् अस्माभिः कृतम् अ आ इति एवं रूपेण, परन्तु तेषाम् उच्चारणस्य अपरः अपि कश्चित् प्रकारः वर्तते। तेषाम् उच्चारणकाले एव नासिकायाः अपि व्यवहारः। उच्चारणकाले आ अनुसारः यदा उच्चारितः तदा आ अनन्तरं नासिका, तदा आङ् इति एवम् उच्चारणं जातम्। परन्तु यदा आकारस्य उच्चारणं भवति तत्काले युगपदेव नासिकायाः अपि व्यवहारः यदि क्रियते, तर्हि कथम् उच्चारणं स्यात्? तदा आ
आ इति शुद्धम, आ इति तत् नासिका सहितं यथा अ अ आ इ ई उ ऊ इति एवं रूपेण नासिकामिश्रितमपि उच्चारणं सम्भवति। तत्र इदम् अवलोक्यं यथा एतावान् कालः आकारस्य उच्चारणार्थं दीयते आ, तर्हि तदानीम् एव नासिकायाः अपि ग्रहणं कर्तव्यम् आ, तदा अयं यः सनासिक ध्वनिः, नासिकया सहितः अयं यः ध्वनिः आकारस्य भवति, अयम् अनुनासिकः आकारः भवति। अयम् आकारः एव, परन्तु नासिका सहितः अयम् आकारः वर्तते। तत्र यः अनुनासिकांशः वर्तते सः न पृथक् ध्वनिः। पृथक् ध्वनिः कदा उच्यते? आकारानन्तरं यदि उच्चारितः तर्हि पृथक् ध्वनिः, परन्तु युगपद उच्चारितः तर्हि अयम् आकारः एव वर्तते। तस्य एकं वैशिष्ट्यम् आगतं, नासिका अपि तत्र उच्चारणे अस्ति, तस्मात् अयम् अनुनासिकः। यदा अस्य लेखनं क्रियते तदा चन्द्रः बिन्दुश्च दीयते, चन्द्रबिन्दुः। तर्हि चन्द्रबिन्दुः इत्यस्य अर्थः अनुनासिकः आकारः, तस्य उच्चारणम् आ। एवञ्च अनुसारस्य लेखनं केवलं बिन्दुदानेन भवति, बिन्दुः लिख्यते, तस्मात् तस्य उच्चारणम् आ अनन्तरं तस्य आ इति ओम् आम् इति ओम् रूपेण उच्चारणं भवेत्। अग्रे कः वर्णः वर्तते तदनुसारम् अनुसारस्य मकारः भवति अथवा तत्तत् वर्गीयः कश्चित् किमपि व्यञ्जनं भवति, सा भिन्ना कथा। परन्तु यदि केवलम् अनुसारः उच्चारणीयः तर्हि ना अनुसारस्य उच्चारणस्थानं नासिका वर्तते, अनुस्वारस्य स्वयं एकः पृथक् वर्णः वर्तते। तस्मात् आ द्वयोः भिन्नगणना कर्तव्या। यदा अनु